अथ श्री पृथ्वी गीता अथ चतुर्दशोऽध्यायः गुण परिवर्तन योगः। मानव उवाच हे पृथ्वी मातरं देवी गुणानां रहसि प्रभो एर्बद्धो मानवो लोके तान् मे व्याख्यातुमर्हसि। कथं गुणैर्नरो बद्धः कथं मुक्तिं प्रपद्यते कथं च देवलोकस्य योग्यतां समुमाप्नुयात्। पृथ्वी माता उवाच शृणु पुत्रे प्रवक्ष्यामि गुणत्रय विभागशः। एह प्रकृति समुत्पन्नेर्जीवो लोके प्रवर्तते सत्वं रजस्तमश्चेति गुणास्त्रयः उदाहृताः। एभिर्बद्धो भवेज्जीवः कर्मसङ्गेः पुनः पुनः। सत्वं निर्मलयात् युक्तं प्रकाशज्ञानकारकं सुखेन बध्नाति जीवं धर्ममार्गे नियोजयन्। रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् कर्मशक्तिं जनयति स्पर्धा च बहुधा नृणाम्। तमस्त्वज्ञानजं पुत्र मोहकारणे मुच्यते आलस्यं निद्रया युक्तं प्रमादं जनयत्युत। सत्वयुक्तो नरो नित्यं सत्यं वदति शुद्धधिः दयान्वितः समः शान्तः सर्वभूतहिते रतः। रजसा प्रेरितो जन्तुः कीर्त्यं सम्पत्तिमिच्छति महद्यपि कर्म कुर्वाणः फलेषु हि निबध्यते। तमसा मोहितो जन्तुः हिंसा द्वेषं च सेवते स्वहितं न विजानाति परहितं कथं पुनः। यदा ज्ञानप्रकाशो वे हृदये सम्प्रवर्तते तदा सत्त्वगुणो ज्ञेयं पुष्पितो जीवनमुद्गमे। लोभः स्पर्धा च चञ्चलभ्यं यदा वर्धन्ति देहिनां तदा रजोभिर्वृद्ध्यं स्यात् कर्मजाले निबध्यते। अन्धकारः प्रमादश्च क्रूरता च निरन्तरं तमसो लक्षणं छेयं पतन्यस्यैव कारणम्। सत्वस्थो यदि देहान्ते धर्मयुक्तो भविष्यति उच्चं लोकं समासाद्य प्रकाशे रमते चिरम्। रजसि स्थितचित्तो यः कर्मसक्तः पुनर्भवेत् मर्त्यलोके पुनर्जन्म कर्मशिक्षां प्रपद्यते। तमसावृते चेतास्तु मोहबन्धनपीडितः दुःखमार्गानुभूयैव पुनर्ज्ञानं प्रपद्यते। सत्त्वात् ज्ञानं समुत्पन्नं रजसः कर्म संभवः तमसो अज्ञान उत्पन्नम् इति नियमः सनातनः। ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः अधो गच्छन्ति तामस्या मोहजालेन पीडिताः। न गुणाः शत्रवो पुत्र न च मित्राणि केवलम् विकासस्य सोपानानि ज्ञेयानि विवेकभिः। रजोऽपि कर्मणो हेतुस् तमसो विश्रमे तथा सत्वं तु मार्गदर्शी स्यात् सम्यग् योगे प्रतिष्ठितम्। अतः सत्वं समाश्रित्य रजः सेवते कर्मसु तमः केवलमात्रेण विश्रामाय नियोजयेत्। यः गुणान् वेत्ति तत्त्वेन न तेषु परिमोह्यति साक्षिवते पश्येते सर्वं ज्ञानदीपप्रकाशितः। मानापमानयोस्तुल्यः सुखदुःखसमो नरः गुणातीतस्य लक्षणं प्रोक्तं मे शृणु तत्त्वतः। मित्रे शत्रौ समं भूत्वा लोभद्वेषविवर्जितः कर्तव्ये नित्युक्तश्च गुणातीतः स उच्यते। यः सर्वेषु मदीयं वे मातृभावं प्रपश्यति सत्वं चातिक्रमेदन्ते प्रेम रूपे प्रतिष्ठितम्। प्रेम धर्मश्च सत्यं च दया च यदि जीवने तदा मानव जातिः स्यात् देवलोकस्य योग्यका। इति ते कथितं पुत्र गुण परिवर्तनं शुभम्।
येन मानव लोकोऽयं देवमार्गं प्रपद्यते। इति श्रीपृथिवीगीतायां गुणपरिवर्तनयोगो नाम 14ोऽध्यायः। ॐ धरादेव्यै नमः। ॐ धरादेव्यै नमः। ॐ धरादेव्यै नमः।